ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम शांति शांति शांति। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः भगवन्तः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् अस्माभिः चैत्रमासे कृष्णपक्षे तृतीयायां बुधवासरे एतदनुसारम् एप्रिल् मासस्य 16 दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं स्वजीवनं धन्यं कर्तुं मङ्गलाचरणपूर्वकं वयं विवेकचूडामणिं प्रविशामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः विवेकचूडामणौ विविधान् विषयान् परिवेशयन्ति। अत्र प्रकरणग्रन्थोऽयम् इति कृत्वा अत्र विविधानि प्रकरणानि सन्ति। यस्य कस्यापि प्रकरणस्य यदि अस्माभिः ध्यानपूर्वकम् अध्ययनं विधीयते स्वाध्यायः क्रियते चेत् ज्ञातुं शक्यते। अत्र त्रयः विषयाः मुख्यरूपेण सन्ति, किन्तु इदानीम् एकस्य नूतनस्य प्रकरणस्य प्रारम्भः भवति इति कृत्वा अस्माभिः पुनरेकवारं सावधानेन भाव्यम्। ब्रह्मतत्त्वस्य चर्चां कृत्वा ब्रह्मतत्त्वमसि भावयात्मनि इति वाक्यं दृढं कारयित्वा पुनः अत्र एकस्य नूतनस्य प्रकरणस्य प्रारम्भो भवति। तत् प्रकरणमस्ति वासनात्यागविधिः। एतस्मिन् प्रकरणे छन्दः परिवर्तनं भवति। एवं च प्रश्नः भवति, यदि ब्रह्मतत्त्वस्य मंथनानन्तरं चिन्तनानन्तरं पुनः एतादृशस्य विषयस्य प्रारम्भः किमर्थं कृतः, तर्हि एतस्य एकमेव कार्यं प्रयोजनमस्ति यत् भगवत्पादाः जानन्ति यत् संसारोऽयम् अतीव विचित्रः।
अतः अस्माकं स्थितिः संसारे अस्ति इति कृत्वा पुनः ते स्मारयन्ति। अत्र अग्रिमः श्लोकः यः अस्माभिः ध्येयः अस्ति, ज्ञेयः अस्ति, सः श्लोकः इत्थं वर्तते। ज्ञाते वस्तुन्यपि बलवती वासनानादिरेषा कर्ता भोक्ताप्यहमिति दृढा यास्य संसारहेतुः प्रत्यग्दृष्ट्यात्मनि निवसता सापनेया प्रयत्नान् मुक्तिं प्राहुस्तदिह मुनयो वासनातानवं यत्। एवं प्रकारेण अत्र यः श्लोकः समर्पितः तस्य श्लोकस्य आदौ पदच्छेदः, ततश्च अर्थबोधः, ततश्च विशिष्टार्थः। अत्र तात्विकं चिन्तनं किम्? अत्र श्लोकस्य तात्पर्यार्थः कः? तर्हि ज्ञाते वस्तुनि अपि बलवती वासना अनादि एषा कर्ता भोक्ता अपि अहम् इति दृढ़ा या अस्य संसारहेतुः प्रत्यग्दृष्ट्या आत्मनि निवसता सा अपनेया प्रयत्नात् मुक्तिं प्राहुः यत् इह मुनयः वासनातानवं यत्। वस्तुतः इति पदच्छेदः, किन्तु अत्र वस्तुतः मुक्तेः लक्षणमपि प्रदत्तं वर्तते। मुक्तेः का व्याख्या? तर्हि यथा श्रीमद्भागवत महापुराणे विविधाः मुक्तयः प्रदर्शिताः सन्ति, विशेषतः तृतीयस्कन्धे। यथा सालोक्यमुक्तिः, सारूप्यमुक्तिः, सायुज्यमुक्तिः, सामीप्यमुक्तिः, साष्टिमुक्तिः, एवं प्रकारेण तत्र मुक्तेः प्रकाराः प्रदर्शिताः सन्ति। किन्तु अत्र मुक्तेः एकं लघुलक्षणमपि प्रदत्तम्, एवं च एकः विषयः अपि विशिष्टः अत्र निरूपितः। तर्हि अत्र किं लक्षणं मुक्तेः? तर्हि भगवत्पादाः कथयन्ति ज्ञाते वस्तुनि। दार्शनिकपरम्परायां वस्तु शब्दस्य अर्थः भवति ब्रह्म, न विस्मर्तव्यम्। तदर्थं द्वौ श्लोकौ अस्माभिः स्मर्तव्यौ। एकः श्लोकः अस्ति शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यावधारणं सा श्रद्धा कथिता सद्भिः यया वस्तूपलभ्यते। विवेकचूडामणौ एव अयं श्लोकः वर्तते। अत्र श्लोकेऽस्मिन् वस्तु शब्दः प्रयुक्तः वर्तते। वस्तु उपलभ्यते अर्थात ब्रह्मतत्वं प्राप्यते। कदा? यदा श्रद्धा अस्ति तदा। तर्हि श्रद्धा का? तर्हि शास्त्रे एवं च गुरुवचने विश्वासः, दृढविश्वासः, अनुरागः, प्रपत्तिपूर्वकं श्रवणम् इति श्रद्धा। एतादृशी श्रद्धा यदा जायते तदा वस्तु उपलभ्यते। अत्र वस्तु नाम ब्रह्म। द्वितीय श्लोकः भागवते अस्माभिः स्मर्तव्यः। धर्मः प्रोज्झितकैतवोऽत्र परमो निरमत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वर सद्योरुध्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्।
तर्हि एतस्मिन् श्लोकेपि एकः शब्दः अस्ति वस्तु। सांसारिकदृष्ट्या वस्तुशब्दस्य अर्थः भिन्नः, दार्शनिकदृष्ट्या वस्तुशब्दस्य अर्थः भिन्नः। केचन लाक्षणिकशब्दाः भवन्ति। लाक्षणिकशब्दाः नाम तस्मिन् तस्मिन् क्षेत्रे, तस्मिन् तस्मिन् विषये, तस्मिन् तस्मिन् शास्त्रे तस्य तस्य शब्दस्य अर्थपरिवर्तनं भवति। भवतु अत्र एतस्य शब्दस्य अयम् अर्थः भवति, किन्तु स एव शब्दः अन्यत्र गच्छति चेत् तस्य अर्थः भिन्नः भवति। उदाहरणरूपेण व्याकरणशास्त्रे यदि अस्माभिः गुणशब्दस्य प्रयोगः क्रियते चेत् अदेङ् गुणः आद् गुणः इति सूत्रद्वयं वर्तते, तत्र गुणशब्दस्य अर्थः तादृशः कृतः। साहित्यशास्त्रे यदि गुणशब्दस्य प्रयोगः क्रियते चेत् माधुर्य ओज प्रसाद इति त्रयः गुणाः। पुराणेतिहासविषये गुणशब्दस्य प्रयोगः क्रियते चेत् सत्वरजतम इति त्रयः गुणाः। संसारदृष्ट्या यदि गुणशब्दस्य प्रयोगः क्रियते, कुत्रचित् आगच्छति श्लोकेषु गुणशब्दः चेत् तस्य अर्थः भवति रज्जु। एवं च कश्चित् बालकः भवति, तस्याग्रे अस्माभिः गुणशब्दस्य प्रयोगः क्रियते चेत् सः बालकः विचारयति मम परीक्षायां कियन्तः गुणाः समागताः, तस्मिन् विषये अयं गुणशब्दः वर्तते। तर्हि अत्र अस्माभिः इदमेव ज्ञेयमस्ति यदत्र वस्तुशब्दस्य प्रयोगः कृतः। तर्हि अत्र उक्तं ज्ञाते वस्तूनि, अर्थात् ज्ञाते वस्तूनि इति सति सप्तमी प्रयोगः अस्ति। ज्ञाते इति सप्तमी एकवचनं, वस्तूनि इति सप्तमी एकवचनं। तर्हि सति सप्तमी प्रयोगः यत्र भवति तत्र सप्तम्यां यत् पदं भवति तत् पदं प्रथमायां स्थापनीयं भवति। एवं च यदा तदा इत्याभ्यां वाक्यं पुनः वक्तव्यं भवति। तर्हि यदा वस्तु ज्ञातं तदा इति ज्ञाते वस्तूनि। एवं प्रकारेण अयम् एकः प्रयोगः वर्तते। सति सप्तमी प्रयोगः संस्कृतभाषायाः एकः विशिष्टः प्रयोगः अस्ति। तर्हि यदा मनुष्यः वस्तुतत्त्वम्, आत्मतत्त्वं, ब्रह्मतत्त्वं जानाति, तत्तत्त्वं यदा ज्ञातं तदा, ब्रह्मतत्त्वं यदा ज्ञातं तदा का अवस्था, का स्थितिः, किं कार्यं, कीदृशी अवस्था, ततः किं, तर्हि भगवत्पादाः कथयन्ति। अत्र एकः तादृशः प्रहारः कृतः वर्तते भगवत्पादैः। भवतु एकवारं भवद्भिः ब्रह्मतत्त्वं ज्ञातं, तथापि बलवती वासना अनादिरेषा, आदि अंतरहिता एषा वासना, तथा न विचारः कर्तव्यः यद् मया ब्रह्मतत्त्वं ज्ञातम् इति कृत्वा संसारस्य कोऽपि विषयः मां न पीडयितुं शक्नोति। एवं प्रकारेण विचारः न कर्तव्यः। अत्र वासना शब्दस्य अर्थः कृतः वर्तते विविधाः सांसारिकाः एषणाः, इच्छाः। साक्षात् एकम् उदाहरणं मनसि आगच्छति। श्रीमद्भागवत महापुराणे चतुर्थस्कन्धे ध्रुवः तपश्चर्यां कर्तुं गच्छति। तपश्चर्यया कीदृशं तपः आचरितं, तर्हि तेन बालकेन यादृशं तपः तस्मिन् समये नाम सतयुगे यत् तपः कृतं तादृशं तपः अद्यावधि केनापि न कृतं। तस्मिन् समये बालकेन कृतं, पश्चात् तादृशं तपः केनचित् प्रबुद्धेन, वयस्केन, वृद्धेन अपि न कृतं। तादृशं तपः आचरितं ध्रुवेण।
तपश्चर्यया भगवत् प्राप्तिः भगवत् दर्शनम् भगवता उक्तं कः भावः कः मनोरथः का याचना कः मनोरथः का अभिलाषा किमिच्छसि। ध्रुवः भगवन्तं स्तौति भगवान् प्रसन्नः भवति तथापि राज्यं याचितं पुनश्च भगवद्दर्शनानन्तरमपि ध्रुवस्य या अपरा माता अस्ति तया मात्रा यानि कठोरवचनानि उक्तानि आसन् तानि वचनानि ध्रुवः न विस्मरति। किमिदं वासना। अत्र इति कृत्वा भगवत्पादाः कथयन्ति यदि एकवारं ब्रह्मतत्त्वस्य ज्ञानं भविष्यति साक्षात्कारः भविष्यति बोधः भविष्यति तत्तत्त्वम् एकवारं ज्ञातं चेदपि यदि संसारे स्थितिः अस्ति चेत् यथा कथमपि यदा कदापि पुनः सांसारिकवासनायाः प्रभावः पतिष्यति। अतः सावधानो भव। भगवत्पादाः कथयन्ति ज्ञाते वस्तुनि अपि इयं बलवती बलवती इति विशेषणं वर्तते वासनायाः। कीदृशी वासना बलवती वासना वासना बलवती अस्ति। यथा महाभारते आगच्छति आशा बलवती राजन् शल्यो जेष्यति पाण्डवान्। तर्हि अत्रापि उक्तं यद् इयं वासना कीदृशी वर्तते बलवती। द्वितीयं च विशेषणं प्रदत्तम् अनादि अनादिकालादियं वासना वर्तते। भगवता नारायणेन यदा प्रकृत्याः आश्रयेण इयं सृष्टिः विरचिता ततः वासनायाः प्रारम्भः जातः इति कृत्वा अस्माकम् अध्यात्मपरम्परायां वारं वारं मध्ये मध्ये भगवत् स्मरणं क्रियते येन वासना निवारणं भवेत्। वासनाद् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते। अतः अस्माभिः प्रणामाः कर्तव्याः। वारं वारं मन्दिरं गन्तव्यं शास्त्राणि पठनीयानि शास्त्राणि श्रोतव्यानि महापुरुषाः आश्रयणीयाः सत्संगः कर्तव्यः ध्यानं कर्तव्यं साधना कर्तव्या। एतत् सर्वम् अस्माभिः वारं वारं मुहुर्मुहुर् पुनः पुनः किमर्थं क्रियते इदमेव कारणम् इयं वासना बलवती अनादि। एषा वासना बलवती अस्ति अनादिकालादस्ति। एवं च एतस्याः दुष्प्रभावः वर्तते। तस्य प्रमाणं किं कया रीत्या ज्ञातुं शक्यते। अत्र वासनायाः किं स्वरूपं प्रदत्तम् एतस्मिन् श्लोके भगवत्पादानां दृष्ट्या वासना अर्थात् किं। तर्हि भगवत्पादाः कथयन्ति कर्ता भोक्ता अपि अहम् इति यदा दृढं भवति तदानीं सा वासना अस्ति इति भवद्भिः स्वीकर्तव्यम्। अहं कर्ता अहं भोक्ता एतादृशः भावः आगच्छति। यत्किमपि करोमि अहं करोमि मत्तः भवति। यदि अहं न करोमि चेत् भवितुं नार्हति। एतादृशः अहं भावः एव वासना। भगवत्पादाः कथयन्ति वासनायाः स्वरूपम्। तर्हि अत्र उक्तम् अहं करोमि इति वृथाभिमानः स्वकर्मसूत्रे ग्रथितो हि लोकः। सुखस्य दुःखस्य न कोऽपि दाता परो ददातीति कुबुद्धिरेषा। अहं करोमीति वृथाभिमानः स्वकर्मसूत्रे ग्रथितो हि लोकः। अहं करोमि अहं भावः आगच्छति। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय इति भगवान् वदति चेद् वरं सः वक्तुं शक्नोति। कारणं सः सर्वं कर्तुं शक्नोति। केवलं वक्तुं शक्नोति इति न।
किन्तु कदाचित् कदाचित् अस्माभिः एतादृशः भावः क्रियते, मत्तः परतरं नान्यत्, मां विना मां विहाय अन्यः कोऽपि इदं कार्यं कर्तुं न शक्नोति, तादृशं कार्यम् अहं कृतवान्। भगवत्पादैः आचार्यचरणैः 32 वर्षात्मके काले यत् कार्यं कृतं तत् कार्यम् अस्माभिः जन्मजन्मान्तरमपि कर्तुं न शक्यते। तथापि अस्माकं विचारः कदाचित् कदाचित् भवति यदिदं कार्यं मया कृतम्, अहं कृतवान्, अहं कृतवती, एतादृशः भावः समुत्पन्नः भवति। किन्तु 32 वर्षात्मके काले भगवत्पादैः यत् कार्यं कृतं तथापि कुत्रापि न उक्तं यद् मया इदं कार्यं कृतम्। 8 वर्षे चतुर्वेदी, 12 सर्वशास्त्रवित्, 16 कृतवान् भाष्यं, 32 मुनिरभ्यगात्। 16 वर्षात्मके वयसि भाष्यं लिखितं। वर्तमान काले कः 16 वर्षात्मकः युवा वा जनः, बालः, छात्रः भाष्यं लिखितुं प्रभवति? तथापि भगवत्पादैः न उक्तं यद् मया भाष्यं लिखितम्। 8 वर्षे चतुर्वेदी, 8 वर्षात्मके काले तु चतुर्णामपि वेदानाम् अध्ययनं। 12 सर्वशास्त्रवित्, 12 वर्षाणि व्यतीतानि, सर्वाण्यपि शास्त्राणि अधीतानि। तथापि अहं भावः नास्ति, अर्थात् वासना त्यागः। तर्हि अत्र उक्तम् अहं भावः अस्ति, अहंता अस्ति, ममता अस्ति, कर्ता भावः अस्ति, भोक्ता भावः अस्ति चेत् कर्तृभावेन भोक्तृभावेन वासनायाः आविर्भावः सञ्जातः इति अवगन्तव्यम्। अत्र उक्तम्। भगवान् श्रीकृष्णः अपि भगवद्गीतायाम् एतस्मिन् विषये कथयति। अहंकार विमूढात्मा कर्ताहमिति मन्यते। कः अहंकारः? तत्र उक्तम्। अहंकार शब्दस्य व्याख्या प्रदत्ता। विमूढात्मा, विमूढात्मा अर्थात् मूर्ख पुरुषः, स एव मूर्खः। कः मूर्खः? यस्मिन् अहंकारः अस्ति सः मूर्खः, मूढः। अहंकारः अस्ति इति कया रीत्या ज्ञातुं शक्यते? केचन जनाः तु तथा वदन्ति, मयि अहंकारः नास्ति, अहं निरहंकारी अस्मि, अयमपि एकः अहंकारः। तर्हि अत्र भगवान् भगवद्गीतायां कथयति कः अहंकारी, कः विमूढः, कः मूर्खः, कः महामूर्खः? तर्हि उक्तं तत्र कर्ता अहम् इति मन्यते। यत्किमपि कार्यं कृत्वा सः विचारयति यदिदं कार्यम् अहं कृतवान्, अहं कृतवती, मया कृतम्, एतादृशः भावः समुत्पन्नः भवति चेत् सः अहंकारः, सा अहंता। अत्र उक्तं वासनात्यागः मुक्तिलाभः, अर्थात् अहंतायाः त्यागः, ममतायाः त्यागः। किन्तु अत्र ममता शब्दस्य प्रयोगः न कृतः, अपि तु भोक्ता शब्दस्य प्रयोगः कृतः। तर्हि अत्र भोक्तृरूपेण कर्तृरूपेण यावदस्माकं चेतसि स्थितिः भवति, विचारः भवति, तावत् कालपर्यन्तं तत्स्वरूपं वासनायाः वर्तते इति अवगन्तव्यम्। तद् वासनास्वरूपम्। अतः अत्र उक्तं किमुक्तम्? अनादिकालाद् एषा कर्ता भोक्ता या अस्य संसार हेतुः, संसारस्य हेतुः संसार हेतु, संसारस्य कारणं संसारस्य योनिः, संसारे आगमनं भवति तस्य कारणं किम्? अत्र उक्तं कर्तृत्वभावः भोक्तृत्वभावः इति संसारे आवागमनस्य कारणम्। अहं करोमि एतादृशः भावः आगच्छति, परमात्मा कथयति पुनः संसारं गच्छ। अस्माकं परंपरा तु तादृशी वर्तते यदस्यां परंपरायां कश्चित् किमपि करोति चेदपि कथयति भगवत् कृपया एतत् जातं, भगवान् करोति, कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः ईश्वरः। अहं क्व, अहं कः, अहं क्व
मत्तः किमपि न भवति, किन्तु परमात्मा सर्वं करोति। इयं परमात्मनः लीला वर्तते। कश्चित् पृच्छति, पूज्यानां दादाजी चरणानां स्मरणं भवति, यदि कश्चित् कथयति ओ भवान् महापुरुषः, एतावत् विशालं विद्यापीठं भागवत विद्यापीठं भवद्भिः निर्मितं, पूज्यानां दादाजी चरणानां न मम ठाकुरजी सर्वं करोति, अहं कः एतत् सर्वं कर्तुं चालयितुं, मम सामर्थ्यं नास्ति। कर्ता कारयिता प्रभुः, कर्ता कारयिता विभुः। अयं भावः यदि दृढः भवति, स्थिरः भवति चेत् कर्तृत्वभावः गच्छति, भोक्तृत्वभावः गच्छति। एवं च अत्र उक्तं, यदि एकवारम् अस्माकं जीवने कर्तृत्वभावः नास्ति, भोक्तृत्वभावः नास्ति चेत् इयमेव मुक्तिः, सदेह मुक्तिः। मुक्तेः अपि द्वौ प्रकारौ, एकः अस्ति सदेह मुक्तिः, द्वितीयः अस्ति विदेह मुक्तिः। सीतायाः पितुः एकं नाम वर्तते जनकः, द्वितीयं नाम अस्ति विदेहराज जनकः। सशरीरम् एव सर्वं त्यक्तं। यदा केनचित् उक्तं यद् भवतां राज्ये तु अग्निदाहः जातः, जनकः सहजरीत्या वदति, मिथिलायां प्रदग्धायां न मे दहति किंचन। मिथिलायाम् अग्निप्रवेशः, अग्निज्वाला, अग्निताण्डवं, तर्हि सा मिथिला मम नास्ति। कीदृशः भावः? तस्मिन् समये तस्य स्थाने यदि अस्माकम् उपस्थितिः भवति, एवं च अस्माकं गृहे राज्ये वा किमपि भवति चेत् वयम् अधीराः भवामः। ओ मम सर्वं गतं, सर्वं नष्टम्, इतः परं मम किं भविष्यति? संसार हेतुः, संसारस्य इदं कारणं। किन्तु जनकेन किम् उक्तं? कारणं विदेह मुक्ति। विदेह मुक्ति नाम तत्र तु यः अर्थः कृतः, किन्तु अस्माभिः अत्र सः अर्थः ज्ञेयः यत् शरीरम् अस्ति, देहः अस्ति, किन्तु तत्र इच्छा नास्ति, अहंता नास्ति, ममता नास्ति। जनकः मिथिलायामेव राज्यं करोति, सः मिथिला नरेशः, किन्तु मिथिलायां प्रदग्धायां न मे दहति किंचन। मम किंचन, मम किमपि न दहति। तर्हि सा स्थितप्रज्ञता, सा स्थिरता, ममता रहिता सा स्थितिः, इयं स्थितिः एव मुक्तिः। तर्हि अत्र एकः एव भावः बहु दृढतया अत्र भगवत्पादैः निरूपितः। सः भावः अस्ति कर्ता भोक्ताप्यहमिति दृढा यास्य संसार हेतुः। अत्र मन्दाक्रान्ता वृत्तम् अस्ति। छन्दः किम् अस्ति? मन्दाक्रान्ता। तर्हि कर्तृत्वभावः नास्ति, भोक्तृत्वभावः नास्ति, अहं भावना नास्ति। एवं च एतत् सर्वं दृढं नास्ति। अस्मासु अपि एतत् सर्वं भवति, किन्तु अस्माभिः आदौ विचारः कर्तव्यः। मयि अहंता अस्ति वा ममता अस्ति इति विचारः न कर्तव्यः, तत्तु अस्ति एव, किन्तु एतत् सर्वं दृढरूपेण अस्ति वा शिथिलरूपेण अस्ति। यदि शिथिलरूपेण अस्ति चेत् वरं, यदि दृढम् अस्ति चेत् एतस्य अर्थः भवति इतोपि अस्माभिः बहूनि जन्मानि स्वीकर्तव्यानि भविष्यन्ति, तदा इयं गमिष्यति वासना। यदि शनैः शनैः शिथिला भवति, अहंता ममता अहं भावः कर्तृत्वभावः भोक्तृत्वभावः एतत् सर्वं शनैः शनैः शिथिलतां प्राप्नोति चेत् एतस्य उत्सवः कर्तव्यः, आनन्दानुभवः कर्तव्यः। यदहम् अध्यात्ममार्गे अस्मि, कारणं मम अहंता ममता शिथिला भवति, नान्यथा दृढ़ा भवति। संसारे गृहे परिवारे यत्किमपि कार्यं भवति, परिवारजनाः यदि परस्परं चर्चां कृत्वा निर्णयं न कुर्वन्ति चेत् यस्मिन् अहंता अधिका अस्ति
यस्मिन् अहं भावः दृढः अस्ति सः किं कथयति? किमर्थं न पृष्टम्? अहं गृहे वा अस्मि, मां पृष्ट्वा सर्वं कर्तव्यं भवति, एवमेव निर्णयः कृतः। स्थानस्य, क्षेत्रस्य, गृहस्य, सुवर्णस्य, सम्पदायाः यस्मिन् कस्मिन्नपि विषये निर्णयः कर्तव्यः भवति। अहं गृहे अस्मि, अहं प्रष्टव्यः, अपृष्ट्वा एव निर्णयः क्रियते। एवं प्रकारेण यदि कश्चित् वदति अस्माभिः साक्षिभावेन तद् द्रष्टव्यं यद् एतस्मिन् कियती अहंता वर्तते, कियती ममता वर्तते। गृहे, परिवारे, संसारे यत्किमपि भवति निर्णयं कुर्वन्ति, अत्र एतद् कृतम्, अत्र एतद् दातव्यमासीत्, अत्र प्रसङ्गः आसीत्, तत्र एतावत् देयं भवति, तदस्माभिः दत्तं। केवलं सूचयन्ति, कथयन्ति, न पृच्छन्ति चेत् आनन्दः कर्तव्यः। धन्यवादः यत् साक्षात् एतत् सांसारिकं कार्यं भवद्भिः सम्पादितं। स्वात्मानं तत्र न स्थापनीयम्। अयं जनः तत्र मास्तु। अनया भावनया शनैः शनैः सर्वेपि व्यवहाराः पूर्णाः भवन्ति। भगवतः इयं कृपा इति कृत्वा अनेन कारणेनैव संसारे बहवः प्रपञ्चाः भवन्ति, कोलाहलाः भवन्ति, कलहः भवन्ति। किन्तु यत् कृतं सुकृतं कृतं, उत्तमं कृतं, बहु शोभनं, तदेव कर्तव्यमासीत्, तथैव कर्तव्यं। पश्चात् कदाचित् केचन तथापि कुर्वन्ति, प्रष्टव्यं भवति, न पृच्छन्ति, किन्तु पश्चात् कथयन्ति यद् करणीयमासीत् इति कृत्वा कृतं, किन्तु अस्माभिः पृच्छापि करणीया आसीत्, किन्तु सा न कृता, तदर्थं क्षमां याचे। पश्चात् एवं प्रकारेण कथनस्य कः लाभः? किन्तु अस्माभिः तेनैव भावेन स्थातव्यं यद् वरं कृतं। कियत् सुवर्णं कुत्र देयमस्ति, कियत् धनं कुत्र देयमस्ति, किं गृहं कस्य नाम्नि कर्तव्यमस्ति, तत्सर्वं कुर्वन्तु भवन्तः यद् रोचते ते। न इदं मम अस्ति, एतस्य एवं प्रकारेण भवति, एवं प्रकारेण न भवति, अहं प्रष्टव्यः भवति, तर्हि अहंता ममता वर्तते। एवं च इयम् अहंता इयं ममता एव संसार हेतुः, संसारस्य कारणम्, आवागमनस्य कारणम्। तर्हि यथा जनकस्य स्थितिः सदेह मुक्तिः विदेह मुक्तिः, सद्यो मुक्तिः क्रम मुक्तिः, एवं प्रकारेण मुक्तेः अपि बहुविधा चर्चा शास्त्रेषु कृता वर्तते। किन्तु अत्र अस्माभिः इदं ज्ञेयमस्ति यत् संसार हेतुः, संसारे आवागमनस्य कारणम् इदमेव वर्तते। किन्तु प्रत्यग्दृष्ट्या आत्मनि निवसता सा अपनेया प्रयत्नात्, अपनेया अर्थात दूरं कर्तव्या, निवसता इति निवासं कृत्वा, आत्मनि अर्थात आत्मनि स्वस्मिन्, स्वस्मिन् निवासं कृत्वा अर्थात स्वस्थतया, बहु स्वस्थतया, तटस्थतया, कूटस्थतया, स्वस्मिन् निवसता, स्वस्मिन् एव निवासं कृत्वा शनैः शनैः एतत् सर्वं निवारणीयम्, एतत् सर्वम् उत्तरदायित्वं समापनीयम्। अत्र आवश्यकता नास्ति। कदा भवति इयं स्थितिः, कदा आगच्छति? यदा मनुष्यः स्वस्मिन् तिष्ठति। स्वस्मिन् तिष्ठति नाम स्वस्थः भवति। अहं मयि अस्मि, यावदस्माकं स्थितिः बाह्यजगति अस्ति तावत् कालपर्यन्तम् एतादृशी मनस्थितिः भविष्यति। कीदृशी स्थितिः? यत् अहंता ममता युता स्थितिः बहिर्मुखत्वेन यदा अस्माकं स्थितिः भवति तदा एतत् सर्वं भविष्यति। किन्तु यदि आभ्यन्तरजगति अस्माकं प्रवेशः, आत्मनि एव रममाणाः भविष्यामः चेदयं प्रश्नः एव नास्ति। आत्मारामः, आत्मारामः कथं मुने? श्रीमद्भागवत महापुराणे चतुर्थस्कन्धे यदा पृथुराज्ञः यज्ञशालायां सनत्कुमाराः आगच्छन्ति तस्मिन् समये पृथुः वदति, भवत्सु कुशल प्रश्नः आत्मारामेषु नेष्यते, कुशला कुशला यत्र न सन्ति मतिवृत्तयः। तर्हि एवं प्रकारेण आत्मारामः,
आत्मनि रममाणाः इति आत्मारामः। एकाकी रमते बुधः, यः बुधपुरुषः भवति सः एकाकी रमते, सः एकः एव रमते। रन्तुम् अन्यस्य आवश्यकता नास्ति, अन्यः कश्चित् भवति चेदेव क्रीडा भवति इति न। आत्मारामः। तर्हि अत्र भगवत्पादैः तदुच्यते यत् प्रयत्नात्, अत्र प्रयत्नः कर्तव्यः भवति। कस्मिन् विषये प्रयत्नः कर्तव्यः? यद् मम स्थितिः मयि भवेत्। अहं बाह्यजगति परिभ्रमणं कर्तुं नेच्छामि, आभ्यन्तरजगति मम प्रवेशः भवेत्। तदर्थं प्रयत्नः कर्तव्यः। यदि एतस्मिन् प्रयत्ने सफलतां प्राप्नुमः चेत् सा एव मुक्तिः इति अत्र भगवत्पादानां कथनं। मुक्तिं प्राहुः, प्राहुः इति अत्र क्रियापदं वर्तते। मुनयः इयं मुक्तिः इति प्राहुः, मुक्तिं प्राहुः। तदिह मुनयो वासनातानवं यत्, वासनातानवं, वासनातानवं नाम वासनायाः निवारणं, निराकरणं, अपनयनं। यदा वासनायाः अपनयनं तदा मुक्तिः। कदा मुक्तिः? यदा अहं स्वस्मिन् भवामि। कदा मुक्तिः? यदा अहं भावं, अहं कर्तृत्वभावं, अहं भोक्तृत्वभावं, अहं अहंतां, ममताम् एतत् सर्वं त्यजामि, तदा मुक्तिः। एवं प्रकारेण अत्र मुक्तेः इदमेकं बहु सम्यक् सोपानं भगवत्पादैः प्रतिपादितं वर्तते। बहु सम्यक् सोपानम् अस्ति इदम्। अस्माकं हस्ते अस्ति इति कृत्वा श्रीमद्भागवत महापुराणस्य माहात्म्ये आगच्छति। मुक्तिः करतले स्थिता, मुक्ति करतले स्थिता नाम अस्माकं हस्ते मुक्तिः वर्तते। कश्चित् अन्यः मुक्तिदाता अस्ति इति न। यदि अहम् इच्छामि चेत् मम मुक्तिः भवति, किन्तु कदा मम मुक्तिः भवति? यदा अहम् अहंतां त्यजामि, ममतां त्यजामि, कर्तृत्वभावं त्यजामि, भोक्तृत्वभावं त्यजामि, वासनां त्यजामि, स्वस्मिन् तिष्ठामि, तदा मुक्तिः। तर्हि इदानीम् एतस्य व्याख्यानस्यापि मुक्तिः, मुक्तिलाभः। द्वाभ्यां श्लोकाभ्यां सत्रमिदं भगवच्चरणयोः समर्प्य एतस्मादपि मुक्तिः। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।